महिष उवाच न देवान्मानुषा दैत्यान्मरणं मे पितामह पुरुषान्न च मे मृत्योर्योषा मां का हनिष्यति तन्मान्मे मरणं नूनं कामिन्या कुरु पद्मज अबला हन्त मां हन्तुं कथं शक्ता भविष्यति। ब्रह्मोवाच यदा कदापि दैत्येन्द्र नार्यास्ते मरणं ध्रुवं नन्नरेभ्यो महाभाग मृतेस्ते महिषासुर व्यासोवाच एवं दत्त्वा वरं तस्मै ययौ ब्रह्मा निजालयम् सोऽपि दैत्यवरप्राप निजं स्थानं मुदान्वितः। राजोवाच महिष कस्य पुत्रोऽसौ कथं जातो महाबली कथं च माहिषं रूपं प्राप्तं तेन महात्मना। व्यासोवाच धनो पुत्रो महाराज विख्यातो क्षितिमण्डले रम्भश्चैव करम्भश्च द्वावास्तां दानवोत्तमो तावपुत्रो महाराज पुत्रार्थं ते पतुस्तपः बहून् वर्षगणान् कामं पुण्ये पच्यन्ते जले करम्भस्तु जले मग्नश्चकार परमं तपः वृक्षं रसालवटं प्राप्य रम्भोऽग्निमसेवत पञ्चाग्निसाधनासक्तः सस्सम्भस्तु यदभवत् ज्ञात्वा शचीपतेर्दुःखम् उद्ययौ दानवौ प्रति गत्वा मञ्चन् नदे तत्र ग्राहरूपं चकारः गत्वा मञ्चनदे तत्र ग्राहरूपं चकारः वासवस्तु करम्भं तं तदा जग्राहपादयोः निजघान च तं दृष्टं करम्भं वृत्रसूदनः भ्रातरं निहतं श्रुत्वा रम्भकोपं परं गतः स्वशीर्षं पावके होतुम् ऐच्छच्चित्त्वा करेणः केशपाशे गृहीत्वाशु वामेन क्रोधसंयुतः दक्षिणेन करेणोग्रं गृहीत्वा कङ्गमुत्तमम् छिनत्ति शीर्षं तत्तावत् वह्निना प्रतिबोधितः उक्तश्च दैत्यमूर्खोऽसि स्वशीर्षं छेत्तुमिच्छसि आत्महत्यातिदुःसाध्या कथं त्वं कर्तुमुद्यतः वरं भरय भद्रं ते यस्ते मनसि वर्तते मा म्रियस्व मृतेनाद्य किं ते कार्यं भविष्यति। व्यासोवाच तच्छ्रुत्वा वचनं रम्भ पावकस्य सुभाषितं ततो ब्रवीद् वचोरम्भ त्यक्त्वा केशकलापकम् यदि तुष्टोऽसि देवेश देहि मे वाञ्छितं वरं त्रैलोक्यविजयी पुत्रः स्यान्न परबलार्दनः अजेयः सर्वथा स स्यात् देवदानवमानवैः कामरूपी महावीर्यः सर्वलोकाभिवन्दितः पावकस्तं ततेत्याह भविष्यति तवेप्सितं
पुत्रस्तव महाभागमरणाद्विरमाधुना यस्यां चित्तं तुरम्भत्वं प्रमदायां करिष्यसि तस्यां पुत्रो महाभाग भविष्यति बलाधिकः व्यासोवाच इत्युक्तो वह्निनारम्भो वचनं चित्तरञ्जनं श्रुत्वा प्रणम्य प्रययो वह्निं तं दानवोत्तमः यक्षैः परिवृतं स्थानं रमणीयं श्रियान्वितं दृष्ट्वा चक्रे तदभावं महिष्यां दानवोत्तमः मत्तायां रूपपूर्णायां विहायान्याञ्च योषितं सा समागाच्च तरसा कामयन्ती मुदान्विता रम्भोऽपि गमनं चक्रे भवितव्य प्रणोदितः सा तु गर्भवती जाता महिषी तस्य वीर्यतः तां गृहीत्वा तपातालं प्रविवेश मनोहरं महिषेभ्यश्च तां रक्षन् प्रिया मनोमतां किल कदाचिन्महिषश्चाञ्च्यः कामार्तस्तामुपाद्रवत् स्वयमागत्य तं हन्तुं दानवसमुपाद्रवत् स्वरक्षार्थं समागत्य महिषं समताडयत् सोऽपि तं निजघानाशु शृङ्गाभ्यां काममोहि